ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम्। जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गम्। रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गम्। सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम्। दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गम्। सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गम्। दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम्। अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गम्। परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम्। लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अछिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम्। काशीक्षेत्रे निवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वराः नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम्। रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकानि च सन्तानम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्। उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्राणां तटाकं दशकृपयोः यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। बिल्वाणां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम्। अन्नदानसहस्रेषु सहस्रोपनयनं तदा अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्। अथ बिल्वाष्टोत्तरशतनामस्तोत्रम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखैर्बिल्वपत्रैश्च अचिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। सर्वत्रैलोक्यकर्तारं सर्वत्रैलोक्यपालनं सर्वत्रैलोक्यहर्तारम् एकबिल्वं शिवार्पणम्। नागाधिराजवलयं नागहारेण भूषितं नागकुण्डलसंयुक्तम् एकबिल्वं शिवार्पणम्। अक्षमालाधरं रुद्रं पार्वतीप्रियवल्लभं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणम्। त्रिलोचनं दशभुजं दुर्गादेहार्धधारिणं विभूत्यभ्यर्चितं देवम् एकबिल्वं शिवार्पणम्। त्रिशूलधारिणं देवं नागाभरणसुन्दरं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणम्। गङ्गाधराम्बिकानाथं फणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्वं शिवार्पणम्। शुद्धस्फटिकसङ्काशं शितिकण्ठं कृपानिधिं सर्वेश्वरं सदा शान्तं एकबिल्वं शिवार्पणम्। सच्चिदानन्दरूपं च परानन्दमयं शिवं वागीश्वरं चिदाकाशम् एकबिल्वं शिवार्पणम्। शिपिविष्टं सहस्राक्षं कैलासचलवासिनं हिरण्यबाहुं सेनान्यम् एकबिल्वं शिवार्पणम्। अरुणं वामनं तारं वास्तव्यं चैव वास्तवं ज्येष्ठं कनिष्ठं गौरीशम् एकबिल्वं शिवार्पणम्। हरिकेशं सनन्दीशम् उच्चैर्घोषं सनातनम् अघोररूपकं कुम्भम् एकबिल्वं शिवार्पणम्। पूर्वजावरजं याम्यं सूक्ष्मं तस्करनायकं नीलकण्ठं जघन्यं च एकबिल्वं शिवार्पणम्। सुराश्रयं विषहरं वर्मिणं च वरूधिनं महासेनं महावीरम् एकबिल्वं शिवार्पणम्। कुमारं कुशलं कूप्यं वदान्यं च महारथं तौर्यातौर्यं च देव्यं च एकबिल्वं शिवार्पणम्। दशकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवम् अशेषपापसंहारम् एकबिल्वं शिवार्पणम्। नीलकण्ठं जगद्वन्द्यं दीननाथं महेश्वरं महापापसंहारम् एकबिल्वं शिवार्पणम्। चूडामणीकृतविभुं वलयीकृतवासुकिं कैलासवासिनं भीमम् एकबिल्वं शिवार्पणम्। कर्पूरकुन्दधवलं नरकार्णवतारकं करुणामृतसिन्धुं च एकबिल्वं शिवार्पणम्। महादेवं महात्मानं भुजङ्गाधिपङ्कणं महापापहरं देवम् एकबिल्वं शिवार्पणम्। भूतेशं खण्डपरशुं वामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं शिवार्पणम्। फालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितखट्वाङ्गम् एकबिल्वं शिवार्पणम्। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्कं वृषभारूढम् एकबिल्वं शिवार्पणम्। सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणम्। दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगपाणिं चन्द्रमौलिम् एकबिल्वं शिवार्पणम्। सर्वलोकभयाकारं सर्वलोकैकसाक्षिणं निर्मलं निर्गुणाकारम् एकबिल्वं शिवार्पणम्। सर्वतत्त्वात्मकं साम्बं सर्वतत्त्वविदूरकं सर्वतत्त्वस्वरूपं च एकबिल्वं शिवार्पणम्। सर्वलोकगुरुं स्थाणुं सर्वलोकवरप्रदं सर्वलोकैकनेत्रं च एकबिल्वं शिवार्पणम्। मन्मथोधरणं शैवं भवभर्गं परात्मकं कमलाप्रियपूज्यं च एकबिल्वं शिवार्पणम्। तेजोमयं महाभीमम् उमेशं भस्मलेपनं भवरोगविनाशं च एकबिल्वं शिवार्पणम्। स्वर्गापवर्गफलदं रघुनाथवरप्रदं नगराजसुताकान्तं एकबिल्वं शिवार्पणम्। मञ्जीरपादयुगलं शुभलक्षणलक्षितं फणिराजविराजं च एकबिल्वं शिवार्पणम्। निरामयं निराधारं निस्सङ्गं निष्प्रपञ्चकं तेजोरूपं महारौद्रं एकबिल्वं शिवार्पणम्। सर्वलोकैकपितरं सर्वलोकैकमातरं सर्वलोकैकनाथं च एकबिल्वं शिवार्पणम्। चित्राम्बरं निराभासं वृषभेश्वरवाहनं नीलग्रीवं चतुर्वक्त्रं एकबिल्वं शिवार्पणम्। रत्नकञ्चुकरत्नेशं रत्नकुण्डलमण्डितं नवरत्नकिरीटं च एकबिल्वं शिवार्पणम्। दिव्यरत्नाङ्गुलीस्वर्णं कण्ठाभरणभूषितं नानारत्नमणिमयं एकबिल्वं शिवार्पणम्। रत्नाङ्गुलीयविलसत्करशाखानखप्रभं भक्तमानसगेहं च एकबिल्वं शिवार्पणम्। वामाङ्गभागविलसद्धम्बिकावीक्षणाप्रियं पुण्डरीकनिभाक्षं च एकबिल्वं शिवार्पणम्। सम्पूर्णकामदं सौख्यं भक्तेष्टफलकारणं सौभाग्यदं हितकरं एकबिल्वं शिवार्पणम्। नानाशास्त्रगुणोपेतं स्फुरन्मङ्गलविग्रहं विद्याविभेदरहितं एकबिल्वं शिवार्पणम्। अप्रमेयगुणाधारं वेदकृद्रूपविग्रहं धर्माधर्मप्रवृत्तं च एकबिल्वं शिवार्पणम्। गौरीविलाससदनं जीवजीवपितामहं कल्पान्तभैरवं शुभ्रं एकबिल्वं शिवार्पणम्। सुखदं सुखनाशं च दुःखदं दुःखनाशनं दुःखावतारं भद्रं च एकबिल्वं शिवार्पणम्। सुखरूपं रूपनाशं सर्वधर्मफलप्रदम् अतीन्द्रियं महामायं एकबिल्वं शिवार्पणम्। सर्वपक्षिमृगाकारं सर्वपक्षिमृगाधिपं सर्वपक्षिमृगाधारं एकबिल्वं शिवार्पणम्। जीवाध्यक्षं जीववन्द्यं जीवजीवनरक्षकं जीवकृज्जीवहरणं एकबिल्वं शिवार्पणम्। विश्वात्मानं विश्ववन्द्यं वज्रात्मा वज्रहस्तकं वज्रेशं वज्रभूषं च एकबिल्वं शिवार्पणम्। गणाधिपं गणाध्यक्षं प्रलयानलनाशकं जितेन्द्रियं वीरभद्रम् एकबिल्वं शिवार्पणम्। त्र्यम्बकं मृडं शूरम् अरिषड्वर्गनाशनं दिगम्बरं क्षोभनाशम् एकबिल्वं शिवार्पणम्। कुन्देन्दुशङ्खधवलं भगनेत्रभिदुज्ज्वलं कालाग्निरुद्रं सर्वज्ञम् एकबिल्वं शिवार्पणम्। कम्बुग्रीवं कम्बुकण्ठं धैर्यदं धैर्यवर्धकं शार्दूलचर्मवसनम् एकबिल्वं शिवार्पणम्। जगदुत्पत्तिहेतुञ्च जगत्प्रलयकारणं पूर्णानन्दस्वरूपञ्च एकबिल्वं शिवार्पणम्। सर्गकेशं महत्तेजं पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्वं शिवार्पणम्। मन्दारमूलनिलयं मन्दारकुसुमप्रियं वृन्दारकप्रियतरम् एकबिल्वं शिवार्पणम्। महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभासुलभं लभ्यम् एकबिल्वं शिवार्पणम्। बीजाधारं बीजरूपं निर्बीजबीजवृद्धिदं परेशं बीजनाशञ्च एकबिल्वं शिवार्पणम्। युगाकारं युगाधीशं युगकृद्युगनाशनं परेशं बीजनाशञ्च एकबिल्वं शिवार्पणम्। धूर्जटिं पिङ्गलजटं जटामण्डलमण्डितं कर्पूरगौरं गौरीशम् एकबिल्वं शिवार्पणम्। सुरावासं जनावासं योगीशं योगिपुङ्गवं योगदं योगिनां सिंहम् एकबिल्वं शिवार्पणम्। उत्तमानुत्तमं तत्त्वम् अन्धकासुरसूदनं भक्तकल्पद्रुमस्तोमम् एकबिल्वं शिवार्पणम्। विचित्रमाल्यवसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यञ्च एकबिल्वं शिवार्पणम्। कुमारं पितरं देवं श्रितचन्द्रकलानिधिं ब्रह्मशत्रुं जगन्मित्रम् एकबिल्वं शिवार्पणम्। लावण्यमधुराकारं करुणारसवारधिं भ्रुवोर्मध्ये सहस्रार्चिम् एकबिल्वं शिवार्पणम्। जटाधरं पावकाक्षं वृक्षेशं भूमिनायकं कामदं सर्वदा गम्यम् एकबिल्वं शिवार्पणम्। शिवं शान्तं उमानाथं महाध्यानपरायणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। वासुक्युरगहारञ्च लोकानुग्रहकारणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम्। शशाङ्कधारिणं भर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यम् एकबिल्वं शिवार्पणम्। शरणागतदीनार्थपरित्राणपरायणं गम्भीरं च वषट्कारम् एकबिल्वं शिवार्पणम्। भोक्तारं भोजनं भोज्यं जेतारं जितमानसं करणं कारणं जिष्णुम् एकबिल्वं शिवार्पणम्। क्षेत्रज्ञं क्षेत्रपालं च परार्धैकप्रयोजनं व्योमकेशं भीमवेशम् एकबिल्वं शिवार्पणम्। भवज्ञं तरुणोपेतं चोरिष्टं यमनाशनं हिरण्यगर्भं हेमाङ्गम् एकबिल्वं शिवार्पणम्। दक्षं चामुण्डजनकं मोक्षदं मोक्षनायकं हिरण्यदं हेमरूपम् एकबिल्वं शिवार्पणम्। महाश्मशाननिलयं प्रच्छन्नस्फटिकप्रभं वेदास्यं वेदरूपं च एकबिल्वं शिवार्पणम्। स्थिरं धर्मं उमानाथं ब्रह्मण्यं चाश्रयं विभुं जगन्निवासं प्रथमम् एकबिल्वं शिवार्पणम्। रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंस्थोमम् एकबिल्वं शिवार्पणम्। फणीन्द्रविलसत्कण्ठं भुजङ्गाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्वं शिवार्पणम्। नागेन्द्रविलसत्कर्णं महीन्द्रवलयावृतं मुनिवन्द्यं मुनिश्रेष्ठम् एकबिल्वं शिवार्पणम्। मृगेन्द्रचर्मवसनं मुनिनामेकजीवनं सर्वदेवादिपूज्यं च एकबिल्वं शिवार्पणम्। निधनेशं धनाधीशम् अपमृत्युविनाशनं लिङ्गमूर्तिमलिङ्गात्मम् एकबिल्वं शिवार्पणम्। भक्तकल्याणदं व्यस्तं वेदवेदान्तसंस्तुतं कल्पकृत्कल्पनाशं च एकबिल्वं शिवार्पणम्। घोरपातकदावाग्निं जन्मकर्मविवर्जितं कपालमालाभरणम् एकबिल्वं शिवार्पणम्। मातङ्गचर्मवसनं विराड्रूपविदारकं विष्णुक्रान्तमनन्तं च एकबिल्वं शिवार्पणम्। यज्ञकर्मफलाध्यक्षं यज्ञविघ्नविनाशकं यज्ञेशं यज्ञभोक्तारम् एकबिल्वं शिवार्पणम्। कलाधीशं त्रिकालज्ञं दुष्टनिग्रहकारकं योगीमानसपूज्यं च एकबिल्वं शिवार्पणम्। महोन्नतमहाकायं महोधरमहाम्भुजं महावक्त्रं महावृद्धं एकबिल्वं शिवार्पणम्। सुनेत्रं सुललाटं च सर्वभीमपराक्रमं महेश्वरं शिवतरं एकबिल्वं शिवार्पणम्। समस्तजगदाधारं समस्तगुणसागरं सत्यं सत्यगुणोपेतं एकबिल्वं शिवार्पणम्। माघकृष्णचतुर्दश्यां पूजार्थं च जगद्गुरोः दुर्लभं सर्वदेवानाम् एकबिल्वं शिवार्पणम्। तत्रापि दुर्लभं मन्येत् नभो मासेन्दुवासरे प्रदोषकाले पूजायाम् एकबिल्वं शिवार्पणम्। तटाकं धननिक्षेपं ब्रह्मस्थाप्यं शिवालयं कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। तुलसी बिल्वनिर्गुण्डी जम्बीरामलकं तथा पञ्चबिल्वमिति ख्यातम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रैश्च पूजयेन्नन्दिकेश्वरं मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम्। सालङ्कृता शतावृत्ता कन्याकोटिसहस्रकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणम्। दन्त्यश्वकोटिदानानि अश्वमेधसहस्रकं सवत्सधेनुदानानि एकबिल्वं शिवार्पणम्। चतुर्वेदसहस्राणि भारताधिपुराणकं साम्राज्यपृथ्वीदानं च एकबिल्वं शिवार्पणम्। सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकं तुलाभागं शतावर्तम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतं बिल्वं योर्चये लिङ्गमस्तके अथर्वोक्तम् अधेभ्यस्तु एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। अष्टोत्तरशतश्लोकैः स्तोत्राध्यैः पूजयेद्यथा त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणां भूहिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम्। पुत्रपौत्रादिकं भोगं भुक्त्वा चात्र यथेप्सितम् अन्ते च शिवसायुज्यम् एकबिल्वं शिवार्पणम्। विप्रकोटिसहस्राणां वित्तदाना च यत्फलं तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम्। त्वन्नामाकीर्तनं तत्त्वं तव पादाम्बुयः पिबेत् जीवनमुक्तो भवेन्नित्यम् एकबिल्वं शिवार्पणम्। अनेकदानफलदम् अनन्तसुकृतादिकं तीर्थयात्राखिलं पुण्यम् एकबिल्वं शिवार्पणम्। त्वं मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्वं शिवार्पणम्। उमया सहितं देवं सवाहनगणं शिवं भस्मानुलिप्तसर्वाङ्गम् एकबिल्वं शिवार्पणम्। सालग्रामसहस्राणि विप्राणां शतकोटिकं यज्ञकोटिसहस्राणि एकबिल्वं शिवार्पणम्। आज्ञानेन कृतं पापं ज्ञाननाभिकृतं च यत् तत्सर्वं नाशमायातु एकबिल्वं शिवार्पणम्। अमृतो भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकाघातात् कण्टकेभ्यो हि मानवाः। एकैकबिल्वपत्रेण कोटियज्ञफलं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। एककाले पठेन्नित्यं सर्वशत्रुनिवारणं द्विकाले च पठेन्नित्यं मनोरथफलप्रदम्। त्रिकाले च पठेन्नित्यम् आयुर्वर्ध्यो धनप्रदम् अचिरात् कार्यसिद्धिं च लभते नात्र संशयः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः लक्ष्मीप्राप्तिः शिवावासः शिवेन समोदते। कोटिजन्मकृतं पापम् अर्चनेन विनश्यति सप्तजन्मकृतं पापं श्रवणेन विनश्यति। जन्मान्तरकृतं पापं पठनेन विनश्यति दिवारात्रकृतं पापं दर्शनेन विनश्यति। क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति। पुस्तकं धारये देहि आरोग्यं भयनाशनम्। इति बिल्वाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। अथ द्वादश ज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यां ये सदङ्गे नगरेतिरम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। महाध्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगाद्यैः केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकमाशुनाशं प्रयाति तं त्र्यम्बकमीशमीडे। सुताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितन्तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनी का समाजे निषेव्यमाणं पिशिताशनैश्च सदैव भीमाधिपप्रसिद्धं तं शङ्करं भक्तहितं नमामि। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापबृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं घृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजे च। इति द्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वरप्रमथनाथ महेश्वराय मन्दारमुख्यबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्जबृन्द सूर्याय दक्षाध्वरनाशकाय। श्रीनीलकण्ठाय वृषभध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय। चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय। दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन समोदते। ॐ नमः शिवाय। अथ श्री अरुणाचलाष्टकम्। दर्शनाद् भ्रसदसि जननात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले। करुणापूरितापाङ्गं शरणागतवत्सलं तरुणेन्दुजटामौलिं स्मरणादरुणाचलम्। समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररथसोपेतं स्मरणादरुणाचलम्। काञ्चनप्रतिमाभासं वाञ्छितार्थफलप्रदं मां च रक्षसुराध्यक्षं स्मरणादरुणाचलम्। बद्धचन्द्रजटाजूटमर्धनारीकलेबरं वर्धमानदयाम्भोधिं स्मरणादरुणाचलम्। काञ्चनप्रतिमाभासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरीध्यानं स्मरणादरुणाचलम्। शिक्षयाखिलदेवारी भक्षितक्ष्वेलकन्धरं रक्षयाखिलभक्तानां स्मरणादरुणाचलम्। अष्टभूतिसमायुक्तमिष्टकामफलप्रदं शिष्टभक्तिसमायुक्तान् स्मरणादरुणाचलम्। विनायकसुराध्यक्षं विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलम्। मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजैः इन्द्रादिपूजितां देवीं स्मरणादरुणाचलम्। सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुखाम्भोजं स्मरणादरुणाचलम्। इति श्री अरुणाचलाष्टकं सम्पूर्णम्। अथ श्री वैद्यनाथाष्टकम्। श्रीराम सौमित्रि जटायुवेद षडाननादित्यकुजाचिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। भक्तः प्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। प्रभूतवातादिसमस्तरोग प्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निविलोचनाय श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। वाक्श्रोत्रनेत्राङ्घ्रिविहीनजन्तोः वाक्श्रोत्रनेत्राङ्घ्रिसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। वेदान्तवेद्याय जगन्मयाय योगीश्वरदेयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। स्वतीर्थमृद्भस्मभृताङ्गभाजां पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजां श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। श्रीनीलकण्ठाय वृषध्वजाय स्रग्गन्धभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। महादेव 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 देव महादेव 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 देव महादेव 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 देव महादेव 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 देव। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। इति श्रीवैद्यनाथाष्टकं सम्पूर्णम्।